नारायणीयं दशकं 4 श्लोकं 6 ध्यायतां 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 सकल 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 ध्यायतां सकल ध्यायतां सकल ध्यायतां सकल मूर्तिम् ईदृशीं मूर्तिम् ईदृशीं मूर्तिम् ईदृशीं मूर्तिमीदृशीं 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 ध्यायतां सकल मूर्तिमीदृशीं ध्यायतां सकल मूर्तिमीदृशीं ध्यायतां सकल मूर्तिमीदृशीं उन्मिषन् मधुरता उन्मिषन् मधुरता उन्मिषन् मधुरता हृत् आत्मनां हृत् आत्मनां हृत् आत्मनां हृतात्मनां हृतात्मनां हृतात्मनाम् उन्मिषन् मधुरता उन्मिषन् मधुरता उन्मिषन् मधुरता हृतात्मनां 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 ध्यायतां सकलमूर्तिमीदृशीं ध्यायतां सकलमूर्तिमीदृशीं ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मधुरता हृतात्मनाम् उन्मिषन् मधुरता हृतात्मनाम् उन्मिषन् मधुरता हृतात्मनां सान्द्रमोदरस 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 रूपम् अन्तरं रूपम् अन्तरं रूपम् अन्तरं रूपमान्तरं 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 सान्द्रमोदरस रूपमान्तरं सान्द्रमोदरस रूपमान्तरं सान्द्रमोदरस रूपमान्तरं ब्रह्म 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 रूपमयि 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 ते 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 ब्रह्मरूपमयिते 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 अवभासते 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 ब्रह्मरूपमयिते वभासते ब्रह्मरूपमयिते वभासते ब्रह्मरूपमयिते वभासते सान्द्रमोदरसरूपमान्तरं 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 ब्रह्मरूपमयिते वभासते ब्रह्मरूपमयिते वभासते ब्रह्मरूपमयिते वभासते ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मधुरता ह्यतात्मनां ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मधुरता ह्यतात्मनां ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन् मधुरता ह्यतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन्मधुरता ह्यतात्मनां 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 सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयितेव भासते ध्यायतां सकलमूर्तिमीदृशीं उन्मिषन्मधुरता ह्यतात्मनां
सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताह्यतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताह्यतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरताह्यतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते।